अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस्तस्मै श्रीगुरवे नमः। यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं य एव सर्वसम्प्राप्तिस्तस्मै श्रीगुरवे नमः। चैतन्य ॐ तद्गुरुदत्तस्य सौम्यं स्निग्धं गुरुरुतेजो धीमहि रामे चित्तलयः भवन्तु नः। ओजः अनिरुद्धरामः प्रचोदयात्। ॐ भूतो दत्तात्रेयो दिगम्बरः स्मर्तृगामी स्वभक्तानाम् उद्धरता भवसङ्कटात्। ॐ त्रिगुणात्मने त्रिविक्रमाय त्रिवज्रधराय त्रिकालसुखदाय नमः।